अपवर्जित विप्लवे शुचौ हृदय ग्राहिणी मंगलास्पदे विमला तव विस्तरे गिराम मतिरादर्श इवाभिदृश्यते। अपवर्जितेति विप्लवः प्रमाणबाधः अन्यत्र बाह्यमल संक्रमः सह अपवर्जितः यस्य तस्मिन् अपवर्जित विप्लवे शुचौ सौषध्यं लोहशुद्धिश्च शुचित्वं तद्वतीत्यर्थः। अतएव हृदयग्राहिणी मनोरमे मंगलास्पदे एकत्र हितार्थ प्रतिपादकत्वात् अन्यत्र मंगलवस्तुत्वाच्च श्रेयस्करे। रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुनग्निं तथा सूर्यं प्रातः पश्येत् सदा बुधः इति पुराणवचनात्। तव गिरां विस्तरे वाक्प्रपञ्चे प्रथने वावशब्दे इति घै प्रतिषेधात् रूदोरप इत्यप। अत एव विस्तारो विग्रहो व्यासः सच शब्दस्य विस्तरः इत्यमरः। मतिः त्वद्बुद्धिः आदर्शे दर्पणे इव दर्पणे मुकुरादर्शौ इत्यमरः। विमला विशदा अभिदृश्यते वाग्वैशद्यादेव मतिवैशद्यम् अनुमीयते तत्पूर्वकत्वात् तस्येत्यर्थः। स्फुटता न पदैरपाकृता न च न स्वीकृतमर्थगौरवम् रचिता पृथगर्थता गिराम् न च सामर्थ्यमपोहितम् क्वचित्। स्फुटतेति पदैः सुप्तिङन्तशब्दैः स्फुटता विशदार्थता न अपाकृता न त्यक्ता अर्थगौरवम् अर्थभूयस्त्वञ्च न स्वीकृतम् स्वीकृतमेवेत्यर्थः। वैशद्यप्रसक्तार्थगौरवाभावनिवर्तनार्थम् नैद्वयम् सम्भाव्यनिषेधनिवर्तने द्वौ प्रतिषेधौ इति वामनः। गिराम् पदानाम् अवान्तरवाक्यानाञ्च पृथगर्थता भिन्नार्थता अपुनरुक्तार्थतेति यावत् रचिता कृता तथा क्वचिदपि सामर्थ्यम् गिराम् अन्योन्यसाकाङ्क्षत्वम् न अपोहितम् न वर्जितम्। अन्यथा दशदाडिमादिशब्दवत् एकवाक्यता न स्यात्। यथा आहुः अर्थैकत्वादेकं वाक्यं सापेक्षं चेद् विभागे स्यात् इति। ननु अर्थगौरवम् इत्यत्र कथं षष्ठी समासः पूरणगुण इत्यादिना प्रतिषेधात्। नैष दोषः ये शुक्लादयः शब्दाः गुणे गुणिनि च वर्तन्ते यथा पटस्य शौक्लियं शुक्लः पटः इति च तेषामेवात्र निषेधात्। ये पुनः स्वतः गुणमात्रवचनाः यथा गौरवं प्राधान्यं रसो गन्धः स्पर्शः इत्येवमादयः तेषाम् अनिषेधात्। तथा तस्थैश्च गुणैः षष्ठी समस्यते इति वचनात् बहुलम् अभियुक्तप्रयोगदर्शनाच्च। बलाकायाः शौक्ल्यमित्यादौ तु भाष्यकारवचनात् असमासः। अत एवाह वामनः पत्रपीतिमादिषु गुणवचनसमासः बालिष्यात् इति। उपपत्तिरुदाहृता बलात् अनुमानेन न चागमः क्षतः इदमीदृगनीदृगाशयः प्रसभं वक्तुमुपक्रमेतकः। उपपत्तिरिति किञ्च बलात् बलम् आश्रित्य
कर्मणि ल्यब्लोपे पंचमी वक्तव्या उपपत्ति ही युक्ति ही उदाहृता पराक्रम पक्षः एव श्रेयानिति युक्तिः उक्तेत्यर्थः उचितं चैतत् महावीरस्येति भावः तथा अनुमानेन युक्त्या आगमः शास्त्रञ्च न क्षतः न हतः किन्तु आगमाविरुद्धमेवोक्तम् अन्यथा तद्विरोधात् अनुमानस्यैव प्रामाण्य भंग प्रसंगादिति भावः एदुक इत्थम क्षात्रयुक्तम इदं वचनम अविद्यमानः ईदृगाशयः इत्थम क्षात्रयुक्ताभिप्रायः यस्य सः अनीदृगाशयः अभिप्रायश्चन्द आशयः इत्यमरः कः प्रसभं हतात् वक्तुम् उपक्रमेत नकोपीत्यर्थः इत्थं वक्तुम् उपक्रमितैव नास्ति वक्ता तु दूरापास्त एवेति भावः केचित् एतत् श्लोकत्रयं निन्दापरत्वेनापि योजयन्ति तदसत् हितोपदेशमात्रतत्परस्य अतिवत्सलस्य राज्ञः मत्सरिण इव महावीरे भ्रातरि विधेये सर्वानर्थमूलभूतनिन्दातात्पर्यकल्पनानौचित्यात् इति अवितृप्ततया तथापि मे हृदयं निर्णयमेव धावति अवसाययितुं क्षमाः सुखं न विधेयेषु विशेषसम्पदः अवितृप्ततयेति तथापि त्वया सम्यं निर्णीतेऽपि मे हृदयम् अवितृप्ततया असन्तुष्टतया अद्यापि संशयगतत्वेनेत्यर्थः निर्णयमेव धावति अनुसरति अपेक्षते इति यावत् अद्यापि निर्णयस्य अनुदयादिति भावः निर्णयानुदये हेतुमाह अवेति विधेयेषु सन्धिविग्रहादिकर्तव्यार्थेषु याः विशेषसम्पदः अवान्तरभेदभूमानः ताः सुखम् अक्लेशेन अवसाययितुम् पुरुषान् प्रति आनुकूल्येन स्वस्वरूपं स्वयमेव शीघ्रं प्रत्याययितुमित्यर्थः स्यतेः ण्यन्तात् अणि कर्मकर्तृकात् तुमुन् नेरणाविति सूत्रस्य अयं विषयः क्षमन्ते इति क्षमाः पचाद्यच् शक्ताः न भवन्ति क्षमं शक्ते हिते त्रिषु इत्यमरः विधेयमात्रस्य सुगमत्वेऽपि तद्विशेषाणां सौक्ष्म्यात् बाहुल्याच्च दुर्ज्ञेयत्वात् अद्यापि निर्णयाकाङ्क्षेति तात्पर्यार्थः अत्र निर्णयधावनं प्रति उत्तरवाक्यार्थस्य हेतुत्वाभिधानात् वाक्यार्थहेतुकं काव्यलिङ्गमलङ्कारः तदुक्तम् हेतोर्वाक्यपदार्थत्वे काव्यलिङ्गमुदाहृतम् इति सहसा विदधीतनक्रियाम् अविवेकः परमापदाम् पदम् वृणते हि विमृश्य कारिणम् गुणलुब्धा स्वयमेव सम्पदः सहसेति क्रियते इति क्रियाम् कार्यम् सहसा अविमृश्येत्यर्थः सहसेत्याकस्मिकाविमर्शयोः इति गणव्याख्याने स्वरादिपाठात् अव्ययम् न विदधीत न कुर्वीत कुतः अविवेकः अविमृश्यकारित्वम् परम् अत्यन्तम् आपदाम् पदम् स्थानम् कारणमित्यर्थः व्यतिरेकेण उक्तम् अर्थम्
अन्वयेन आह वृणत इति गुणलुब्धाः गुणगुर्ध्नवः इति स्वयंवरहेतूक्तिः संपदः श्रियः विमृश्य करोतीति विमृश्यकारी उपपदमतिंग इति समासः तं स्वयमेव वृणते भजन्ते हि वृं संभक्तौ इति धातुः तस्मात् विमृश्यैव प्रवर्तितव्यम् इत्यर्थः अत्र सहसा विधाननिषेधलब्धविमृश्यकारित्वरूपकारणस्य आपद्रूपव्यतिरेककार्येण समर्थनात् वैधर्म्येण अर्थान्तरन्यासः द्वितीयार्थेन च स एव साधर्म्येणेति ज्ञेयम् अभिवर्षति योनुपालयन् विधिबीजानि विवेकवारिणा स सदा फलशालिनीं क्रियां शरदं लोक इवाधितिष्ठति अभीति यः पुमान् विधीयन्ते इति विधयः कृत्यवस्तूनि बीजानीवेति उपमितसमासः शरदं लोक इवेति वाक्यगतोपमानुसारात् तानि विधिबीजानि विवेकः वारी इव तेन विवेकवारिणा पूर्ववत्समासः अनुपालयन् प्रतीक्षमाणः संरक्षन् अभिवर्षति सिञ्चति सः पुमान् फलं साधननिष्पाद्यः अर्थः सस्यञ्च सस्ये हेतुकृते फलम् इत्युभयत्रापि अमरः तच्छालिनीं क्रियां कर्म लोकः जनः लोकस्तु भुवने जने इत्यमरः शरदमिव सदा नित्यम् अधितिष्ठति सदा क्रियाफलं प्राप्नोत्येव न कदाचित् व्यभिचरतीत्यर्थः साहसिकस्य काकतालीयन्यायेन फलसिद्धिः विवेकिनस्तु नियतेति भावः अत्र फलशब्देन सस्यहेतुकृतयोः अर्थयोः अभेदाध्यवसायात् श्लेषमूलातिशयोक्तिः तदनुगृहीता च उपमेत्यनुसन्धेयम् शुचि भूषयति श्रुतं वपुः प्रशमस्तस्य भवत्यलङ्क्रिया प्रशमाभरणं पराक्रमः स नयापादितसिद्धिभूषणः शुचीति शुचि सम्प्रदायशुद्धं श्रुतं शास्त्रश्रवणं कर्तृ वपुः भूषयति अन्यथा विद्वान् पुरुषः शोच्यः इति भावः तस्य श्रुतस्य प्रशमः क्रोधोपशान्तिः अलङ्क्रिया भूषणं भवति अन्यथा श्रुतवैफल्यादिति भावः पराक्रमः सत्यवसरे शौर्यं प्रशमस्य आभरणं भवति अन्यथा सर्वैः परिभूयते इति भावः सः पराक्रमः नयापादिता नीतिसंपादिता विवेकपूर्विकेति यावत् सा चासौ सिद्धिश्च सैव भूषणं यस्य सः तथोक्तः अन्यथा साहसिकस्य सिद्धेः काकतालीयत्वेन पक्षे पराक्रमवैयर्थ्यं स्यादिति भावः वपुषो भूष्यतैवात्र सिद्धेः भूषणतैव तु उभयं मध्यमानां तु तेषां पूर्वोत्तरेच्छया इति विवेकः एवं विशिष्टसिद्धेः अनन्यभूषितायाः एव भूषणत्वोक्त्या सर्वोत्तरतया स्तुतिः गम्यते अत्र उत्तरोत्तरस्य पूर्वपूर्वविशेषणत्वात् एकावल्यलङ्कारः तदुक्तम् यत्र विशेषणभावं
पूर्वं पूर्वं प्रतिक्रमेणैव भजति परं परं एषा अलंकृतिः एकावली कथिता इति मतिभेदतमस्तिरोहिते गहने कृत्यविधौ विवेकिनां सुकृतः परिशुद्ध आगमः कुरुते दीपैवार्थदर्शनम् मतीति मतिभेदः कार्यविप्रतिपत्तिः मतिभेदः तमः इवेति उपमितसमासः दीप इवेति उपमानुसारात् तेन तिरोहिते आच्छन्ने अत एव गहने दुरवगाहे कृत्यविधौ कार्यानुष्ठाने विवेकिनां सुकृतः सदभ्यस्तः अत एव परिशुद्धः निश्चितः अन्यत्र सुविहितः प्रवातादिदोषरहितश्च आगमः शास्त्रम् आगमशास्त्र आयाते इति विश्वः दीप इव अर्थदर्शनम् कार्यज्ञानम् वस्तुप्रतिभासनम् च कुरुते स्पृहणीयगुणैर्महात्मभिः चरिते वर्त्मनि यच्छताम् मनः विधिहेतुरहेतुरागसाम् विनिपातोऽपि समः समुन्नतेः स्पृहणीयेति स्पृहणीयगुणैः लोकश्लाघ्यगुणैः महात्मभिः सज्जनैः चरिते अनुष्ठिते वर्त्मनि आचारे मनः यच्छताम् निदधताम् सन्मार्गेण व्यवहरताम् इत्यर्थः विधिहेतुः दैवनिमित्तकः विधिर्विधाने दैवे च इत्यमरः अत एव आगसाम् अपराधानाम् अहेतुः विनिपातः दैविकानर्थोऽपि विनिपातोपपाते स्यात् दैवादिव्यसनेऽपि च इति विश्वः समुन्नतेः अतिवृद्धेः समः तुल्यः दैविकेषु पुरुषस्य अनुपालभ्यत्वादिति भावः यथाः कामन्दकः यत्तु सम्यगुपक्रान्तम् कार्यमेति विपर्ययम् पुरुषस्त्वनुपालभ्यः दैवान्तरितपौरुषः इति शिवमौपयिकम् गरीयसीम् फलनिष्पत्तिमदूषितायतीम् विगणय्य नयन्ति पौरुषम् विजितक्रोधरया जिगीषवः शिवमिति जिगीषवः विजयेच्छवः नृपाः विजितक्रोधरयाः जितक्रोधवेगाः सन्तः गरीयसीम् प्रभूताम् अदूषितायतीम् अक्षतोत्तरकालाम् स्वन्तामित्यर्थः फलनिष्पत्तिम् फलसिद्धिम् विगणय्य फलवत्त्वम् निश्चित्येत्यर्थः पौरुषम् पुरुषकारम् शिवम् अनुकूलम् औपयिकम् उपायम् विनयादित्वात् स्वार्थे ठक् उपायात् ह्रस्वत्वञ्च नयन्ति प्रापयन्ति पौरुषम् उपायेन योजयन्तीत्यर्थः न अनिश्चितफलम् कर्म कुर्वते इति भावः यथाः कामन्दकः निष्फलम् क्लेशबहुलम् सन्दिग्धफलमेव च न कर्म कुर्यान्मतिमान् सदा वैरानुबन्धि च इति नयति हि प्रापणार्थे द्विकर्मकः अत्र पौरुषस्य कर्तृस्थकर्मत्वेऽपि उपायस्य अतथात्वात् क्रोधम् विनयते इत्यादिवत् कर्तृस्थे चा शरीरे कर्मणि इति आत्मनेपदम् न भवति।